Namaste. Welcome to the Global Festival of Oneness celebrating the life and works of Adi Shankara, organized by Indica Moksha. My name is Anuradha and I'm the host of this session. Let us start with a prayer. Sada Shiva Samarambham Shankaracharya Madhyamam Asmadacharya Paryantam Vande Guru Paramparam. Today we have a talk in Sanskrit on the nature of cognition by Dr. Ganesh Ishwar Bhatt. Before we get on to the talk, I'd like to introduce the speaker. Dr. Bhatt is HOD and professor in Advaita Vedanta Department, Rashtriya Sanskrit Sanstha, Rajiv Gandhi Campus, Sringeri. Born in Karnataka, he had his Krishna Yajurveda Adhyayana at the Swarnavali Mutt. After studying Advaita Vedanta under Sri Gangadharendra Saraswati Swamiji, he has qualified in the title examination Vidwan MA from Karnataka Sanskrit University and MA in Sanskrit from the Karnataka State Open University, Mysore. He received his Vidya Varidhi PhD degree from the Rashtriya Sanskrit Vidyapeeth, Tirupati, for the thesis named A Critical Study of Advaita Philosophy in Vishnu Purana on the basis of Sridhariya commentary. He completed his Shiksha Shastri B.Ed in Rajiv Gandhi Campus, Sringeri. He has edited 7 books and has written several research articles in Sanskrit and Kannada language. He has delivered lectures in several religious programs and participated in many Vakyartha Sabhas and Kavi Goshtis in different parts of the country. Welcome, Dr. Bhatt. Just a note for the viewers, we'll not have any English summary of this talk at the end. Please go ahead. Sadashiva Samarambham Shankaracharya Madhyamam Asmadacharya Paryantam Vande Guru Paramparam Bharati Karunapatram Bharati Padabhushanam Bharati Padamarudham Bharati Tirthamashraye Vidyavinaya Sampannam Veetaragam Vivekinam Vande Vedanta Tattvajnam Vidhushekara Bharati Dakshinamnaya Sringeri Sharada Peethadishwaranam जगद्गुरूणां श्री श्री भारती तीर्थ महास्वामिनां चरणकमलयोः साष्टांग प्रणामान् समर्प्य तत्करकमल संजातानां जगद्गुरूणां विधुशेखर भारती महास्वामिनां चरणयोः सभक्ति श्रद्धं नत्वा अस्यां व्याख्यानमालायां श्री शंकर भगवत्पादानां जन्मदिवसम् उपलक्ष्य आयोजितायां सप्तम्यां वैश्विक महोत्सवाख्यायां व्याख्यानमालायां भागं ग्रहीतुं हर्षम् अनुभवामि। बहुभ्यः वर्षेभ्यः अयं कार्यक्रमः प्रवर्तते इति भवन्तः जानन्ति। अस्मिन् दिने मया वेदान्त वाक्यजन्य वृत्तिविषयस्य स्वरूपम् इति इमं विषयं स्वीकृत्य व्याख्यानं कर्तुमिष्यते। भवन्तः जानन्ति अद्वैतं ब्रह्मैव सत्यं जगन्मिथ्या इति अस्माकं श्रीशंकर भगवत्पादानाम् आर्षः सिद्धान्तः। अस्मिन् ब्रह्मणि किं प्रमाणम्, अद्वैते किं प्रमाणम् इत्युक्तौ वेदान्ताः एव। वेदान्तो नाम उपनिषत्। अतः स्वयं भगवान् सूत्रकारः शास्त्रयोनित्वात् इति सूत्रं रचयामास। शास्त्रम् उपनिषद्वाक्यं, तत्रापि तत्त्वमस्यादिवाक्यं शास्त्रम् इति अनेन पदेन विवक्षितम्। यतः शास्त्रपदेन श्रुतेः ग्रहणे सति यद्वाक्यं कर्मविधायकम् अथवा उपासनाविधायकं तदिह न गृह्यते, किन्तु अद्वितीयब्रह्मबोधकं यद्वाक्यं तत्त्वमस्यादिकं तदेव शास्त्रं, तदेव योनिः प्रमाणं ब्रह्मणि, तथा च शास्त्रप्रमाणकम् उपनिषद्वाक्यप्रमाणकम् अद्वैतं ब्रह्म। तत्र अयं कश्चन प्रश्नः समुत्तिष्ठति। अद्वैतं ब्रह्म शास्त्रप्रमाणकं, शास्त्रं प्रमाणं चेत् तत्र प्रमेयं भवति ब्रह्म।
किन्तु ब्रह्मणः प्रमेयत्वं न सम्भवति इति सिद्धान्तः। तत्र एतदप्रमयम् इति बृहदारण्यकश्रुतिः। एवं शास्त्रे तत्र तत्र निरूप्यते ब्रह्म प्रमाणानामपि अविषयः, अतः अप्रमेयं ब्रह्म। तर्हि अप्रमेये ब्रह्मणि वेदान्ताः कथं प्रमाणानि भवन्ति? यदि वेदान्ताः ब्रह्मणि प्रमाणमित्युच्यते तर्हि ब्रह्म प्रमेयं स्यात्। यदि ब्रह्म अप्रमेयम् इत्युच्यते तर्हि तस्मिन् ब्रह्मणि किमपि प्रमाणमेव भवितुं नार्हति। अस्य विरोधस्य परिहाराय अयं विषयः अस्माभिः ज्ञातव्यः अस्ति। उपनिषद् वाक्यं ब्रह्म बोधयति, कथं बोधयति? यथा लोके प्रमाणान्तरं प्रत्यक्षम् अनुमानं वा अथवा कश्चन लौकिकः शब्दः तत्प्रमाणं यथा स्वविषयं बोधयति, तथा किं वेदान्तवाक्यं ब्रह्म बोधयति वा इति विचार्यमाणे अत्र अस्ति वैलक्षण्यम्। इतराणि प्रमाणानि स्वस्वविषयं यथा बोधयन्ति तथा वेदान्तवाक्यं ब्रह्म न बोधयति। कथं वैलक्षण्यम् इत्युक्तौ, यथा ब्रह्म भिन्नं सर्वम् अचेतनम्, अचेतनस्य स्वयं प्रकाशो नास्ति। यदि सः विषयः प्रकाशनीयः तर्हि तत्र प्रमाणव्यापारः अपेक्षते। घटादिषु लौकिकेषु विषयेषु प्रत्यक्षं वा अनुमानं वा यत्किञ्चित् प्रमाणं भवति, इदं तु ब्रह्म वेदान्तप्रमाणकम्। अत एव श्रुतिशिखोत्थाखण्डधीगोचरः इति एकं पदं ब्रह्मणि प्रयुज्यते। श्रुतिशिखोत्थाखण्डधीगोचरः, श्रुतीनां शिखा इव शिखा वेदान्तवाक्यं, तज्जन्यः यः अन्तःकरणवृत्तिरूपः साक्षात्कारः, तस्मिन् साक्षात्कारे ब्रह्मविषयः इति तस्य अर्थः। इदमेव मोक्षसाधनीभूतं ज्ञानम् इत्युच्यते। यतः ज्ञानं ब्रह्मणः स्वरूपं, तथापि तत् केवलम् उत्पत्तिविनाशरहितं चैतन्यं मोक्षसाधनत्वम् इति नोच्यते। यतः न तस्य उत्पत्तिः न वा विनाशः, तत्तु सर्वदा अस्ति। तर्हि किं ज्ञानमोक्षस्य साधनं? तत्त्वमस्यादिवाक्यजन्यं ज्ञानम्। तत्र इदं ज्ञानं न आत्मनः स्वरूपं, किन्तु इदं वृत्तिरूपं। वृत्तिः नाम अन्तःकरणस्य विषयाकारेण परिणामः। अन्तःकरणस्य सावयवत्वाद् अनेके परिणामाः भवन्ति। ते परिणामाः वृत्तिः इति शब्देन कथ्यन्ते। तत्र बहुविधाः वृत्तयः मनसः। अनन्तं वै मनः इत्युच्यते। मनसि अनन्ताः वृत्तयः सन्ति, तेन मनः अनन्तम् इत्युच्यते। किन्तु सर्वाः वृत्तयः ज्ञानशब्देन नोच्यन्ते। तत्र बृहदारण्यकोपनिषदि कामः संकल्पो चिकित्सा, श्रद्धा अश्रद्धा, धृतिरधृतिः, ह्रीर्धीर्भीरित्येतत् सर्वं मन एव इति श्रुतिः। अनेकाः वृत्तयः अत्र सङ्कीर्तिताः। तत्र धीः इति एकं पदमस्ति। तेन धीपदेन वृत्तिरूपज्ञानम् अभिप्रेतम्। अतः वृत्तिरूपं ज्ञानं यदा जायते तदा तत्र कश्चन विषयः भवति। अतः वेदान्तवाक्यजन्यवृत्तौ अपि ब्रह्मविषयः, वृत्तिज्ञाने ब्रह्मविषयः। तर्हि वृत्तिः ज्ञानमिति शब्दद्वयं यदा अस्माभिः प्रयुज्यते, अयं विवेकः तत्र कर्तव्यः। ज्ञानं वस्तुतः केवलं ज्ञानं नोत्पद्यते, किन्तु विषयाकारा वृत्तिः यदा जाता, तस्यां वृत्तौ चैतन्यस्य प्रतिबिम्बे सति तत् चैतन्यम् अर्थात् वृत्तौ प्रतिबिम्बितं चैतन्यम् अथवा चैतन्य प्रतिबिम्बोपेता वृत्तिः, एतदेव ज्ञानशब्देन उच्यते। यदा इदं ज्ञानं जायते तदा एवं प्रक्रिया, यथा
लोके एकं घटः इति विषयं स्वीकुर्मः। प्रत्यक्षेण यदा घटं पश्यामः तत्र इयं प्रक्रिया भवति। यदा चक्षुरिन्द्रियं घटस्य प्रकाशनाय प्रवर्तते तदा प्रथमतः घटाकारवृत्तिर्जायते। सा च वृत्तिः विषयदेशं प्राप्नोति। किन्तु देशः यत्र अस्ति तत्र वृत्तेः गमने सत्यपि विषयः जडत्वात् पूर्वं स्वयं न प्रकाशते, अज्ञानेन तदावृतं भवति। तस्य अज्ञानस्य नाशाय वृत्तिः प्रवर्तते। एवञ्च घटाकारावृत्तिः जाता चेत् सा घटविषयकम् आवरणं निवर्तयति। एवञ्च आवरणनिवृत्तिः वृत्तेः कार्यम्। आवरणे निवृत्तेपि स्वयं घटः न प्रकाशते। कुतः न प्रकाशते? यतः सः जडः। जडत्वादेव आवरणनिवृत्तौ अपि घटः न प्रकाशते। तर्हि तस्य घटस्य प्रकाशनाय ज्ञानम् अपेक्षितं। तदेव ज्ञानं वृत्तौ प्रतिबिम्बितं चैतन्यम्। तस्य चिदाभासः इत्यपि नाम। तेन चिदाभासेन घटः प्रकाश्यते। यदिदं घटप्रकाशकं चैतन्यं चिदाभासशब्दवाच्यम् अनेन घटः प्रकाश्यते, इदानीं घटः प्रकाशते। एतावता कार्यद्वयम् अस्माभिः अत्र द्रष्टुं शक्यं। प्रथमतः घटगतस्य आवरणस्य निवृत्तिः, अनन्तरं वृत्तौ प्रतिबिम्बितेन चैतन्येन घटस्य प्रकाशनम्। तत्र प्रथमं वृत्तिव्याप्यम् इत्युच्यते। वृत्त्या यः आवरणस्य भङ्गः क्रियते तदानीं सः विषयः वृत्तिव्याप्यः इत्युच्यते। अनन्तरं यत् चैतन्यं स्फुरति घटप्रकाशकं तदेव चैतन्यं फलमित्युच्यते। तेन घटः फलव्याप्यः इत्युच्यते। तथा च वृत्तिव्याप्यत्वं फलव्याप्यत्वम् इति इदम् अंशद्वयं घटे भवति, सर्वेषु ब्रह्मभिन्नेषु भवति। किन्तु यदा तत्त्वमस्यादिवाक्येन ब्रह्मगोचरा वृत्तिर्जाता तदानीं सा वृत्तिः ब्रह्मगतम् आवरणं निवर्तयति। यतः अज्ञानेन आवृतत्वात् तावत्पर्यन्तम् आत्मस्वरूपम् अप्रकाशमानमासीत्। अतः इदानीं वेदान्तवाक्यं यदा प्रवर्तते तदा किं भवति? वेदान्तवाक्यजन्या वृत्तिः ब्रह्मगतम् आवरणं निवर्तयति। एतावदेव वृत्तेः कार्यम्। इतः परं किं वृत्तौ प्रतिबिम्बितेन चैतन्येन ब्रह्म न प्रकाश्यते वा इति चेत् तस्य अपेक्षा नास्ति। घटादीनां जडत्वात् ते स्वप्रकाशाः न भवन्ति, परप्रकाश्याः अथवा अस्वप्रकाशाः इत्युच्यन्ते। किन्तु ब्रह्म स्वप्रकाशं, तेन आवरणं यदा निवृत्तं तदा ब्रह्म स्वयमेव प्रकाशते। यथा क्वचित् प्रकोष्ठे अन्धकारः अस्ति, स च प्रकोष्ठः पिहितोऽपि यदा वयं द्वारम् उद्घाट्य अन्तः प्रविशामः तदा तत्र दीपः अस्ति चेदेव तत्रत्याः विषयाः प्रकाशन्ते। दीपः स्वयं प्रकाशते, घटस्तु स्वस्य प्रकाशनाय दीपम् अपेक्षते। तद्वत् ब्रह्मणः प्रकाशनाय अन्तःकरणवृत्तौ प्रतिबिम्बितं चैतन्यं नापेक्षते, आवरणनिवृत्तौ ब्रह्म स्वयं प्रकाशते। एवञ्च ब्रह्मणि वृत्तिव्याप्यत्वम् अस्ति। वेदान्तवाक्यजन्यवृत्त्या ब्रह्मणः आवरणं निवर्तते, किन्तु फलव्याप्यत्वं नास्ति। कुतः नास्ति? यतः स्वप्रकाशं ब्रह्म, तत्र अन्यः चिदाभासः नापेक्षते। यथा सूर्यः अन्येन प्रकाशेन प्रकाश्यते इति न सम्भवति। अयं विषयः बहुत्र ग्रन्थेषु प्रतिपादितः। तत्र श्लोकरूपेण पञ्चदशीकाराः एवं वदन्ति, वृत्तितत्स्थचिदाभासौ द्वावेतौ व्याप्नुतो घटं तत्राज्ञानं धिया नश्येत् आभासेन घटस्फुरेत्। वृत्तिः तत्स्थः चिदाभासः एवं एतौ द्वौ घटं व्याप्नुतः।
तत्र अज्ञानम् आवरणं धिया नश्यति वृत्त्या नश्यति आभासेन चिदाभासेन घटः स्फुरति प्रकाशते इदम् अन्येषु विषयेषु स्वयं प्रकाशरूपत्वात् नाभास उपयुज्यते इत्यस्ति। एवञ्च फलव्याप्यत्वं ब्रह्मणः निराक्रियते वृत्तिव्याप्यत्वम् अस्ति। इदानीं यः प्राक् विरोधः उद्भावितः आसीत् स परिहृतो भवति। कथं? ब्रह्मणि वृत्तिव्याप्त्यर्थं वेदान्तवाक्यरूपं प्रमाणम् अपेक्षितम्, अतः वेदान्ताः ब्रह्मणि प्रमाणम्। तर्हि अप्रमेयं ब्रह्म इत्यस्य कोऽर्थः? वृत्तिजन्येन वृत्तौ प्रतिबिम्बितेन चैतन्येन ब्रह्म न प्रकाश्यते, अतः फलव्याप्यत्वं नास्ति, तेन ब्रह्म अप्रमेयम् इत्यपि उच्यते। एवञ्च इदं सिद्धान्तद्वयमपि परस्परं विरुद्धं नास्ति, इदं द्वयमपि सङ्गच्छति। भाष्यकाराः अपि तत्र तत्र एवं वाक्यानि वदन्ति, यथा समन्वयाधिकरणे न हि शास्त्रम् इदन्तया विषयभूतं ब्रह्म प्रतिपिपादयिष्यति। किं तर्हि? अविद्याकल्पितम् अविशतया प्रत्यगात्मत्वेन ब्रह्म बोधयत् अविद्याकल्पितं वेद्य वेदितृ वेदनादिभावम् अपनयति। एवञ्च वेद्यं वेदिता वेदनम् इति द्वैतं नावशिष्यते, किन्तु स्वरूपभूतं प्रत्यगात्मभूतं ब्रह्म तेन रूपेण वेदान्ताः ब्रह्म उपदिशन्ति। अतः ब्रह्मणि वेदान्तानां प्रमाणत्वमपि अस्ति, ब्रह्म अप्रमेयम् इत्यपि। अनन्तरम् अस्मिन्नेव विषये द्वितीयः अंशः विवक्षितः। वेदान्तवाक्येन यदा ब्रह्माकारा वृत्तिर्जाता सा वृत्तिः कीदृशं ब्रह्म विषयीकरोति। कीदृशं ब्रह्म इत्युक्तौ किम्? अनेकानि ब्रह्माणि सन्ति। भाष्यकारैः स्वयमयं प्रश्नः उत्थापितः, किम् अनेकानि ब्रह्मरूपाणि इति प्रश्नं कृत्वा बाढमिति अङ्गीकृतं। तत् कथं? केवलं ब्रह्म निरुपाधिकं तत्र अनेकत्वं नास्ति, किन्तु उपाधौ सति उपाधिकृतानि अनेकानि रूपाणि ब्रह्मणः भवन्ति। तानि यद्यपि मिथ्याभूतानि तथापि व्यवहारदशायां भवन्ति। इदानीं वेदान्तवाक्यजन्या वृत्तिः इयं किम् उपाधिना सहितं ब्रह्म विषयीकरोति उत केवलं ब्रह्म विषयीकरोति? शुद्धं ब्रह्म तत्र विषयः उत उपहितम् उपाधिना सहितम् इति प्रश्नः। तदा अस्य विषयस्य निरूपणे भामतीप्रस्थाने विवरणप्रस्थाने च कश्चन मतभेदः लक्ष्यते। यतः प्रथमतः भामतीमतं स्वीकृत्य आलोचयामः, तद्रीत्या अत्र उपहितं ब्रह्म विषयः। वेदान्तवाक्यजन्यवृत्तौ विषयः उपहितं ब्रह्म, तत्र उपाधिरस्ति, उपाधिना सहितमेव ब्रह्म विषयीकरोति। तत्र झटिति प्रश्नः, संसारदशायां यः कश्चन उपाधिः ब्रह्मणः भवितुम् अर्हति? वयं निरूपणकाले अवश्यं वदामः, माया ब्रह्मणः उपाधिः, अन्तःकरणम् अथवा अविद्या जीवस्य उपाधिः। एवञ्च उपाधिः अन्यत्र निरूपयितुं शक्यः, किन्तु यदा मोक्षसाधनीभूतम् इदं वृत्तिज्ञानम् उत्पद्यते, अस्यां दशायां को वा उपाधिः भवति? उपाधिः अन्यः निरूपयितुं न शक्यते। कथं तर्हि उपहितं ब्रह्म इत्युच्यते? यदि चेत् अन्यस्य उपाधेरभावेपि तदानीं वृत्तिरेव उपाधिः इत्युच्यते। वेदान्तवाक्यजन्या वृत्तिस्तु अस्त्येव, केवलं ब्रह्म तस्यां दशायां नास्ति। अतः अन्यस्य कस्यचित् उपाधेरभावेपि वृत्तिरूपः अयम् उपाधिः अस्ति। अतः वृत्त्या उपहितं ब्रह्म वृत्तेः विषयः। तत्र पुनः प्रश्नः, तर्हि कथमिदं सम्भवति? वृत्तिः वृत्त्या सहितं ब्रह्म कथं विषयीकुर्यात्?
यतः वृत्तिः उपहितं ब्रह्म विषयीकरोति, अर्थात् वृत्त्या सहितं ब्रह्म विषयीकरोति, तर्हि वृत्तिः वृत्तिमेव विषयीकरोति इति आयाति। इदं कथं सम्भवति? स्वस्य स्वविषयत्वं कथम्? तत्र उच्यते वृत्तिः अत्र उपाधिशब्देन उक्ता। एतदर्थम् अस्माभिः उपाधिशब्दस्य अर्थः ज्ञातव्यः। उपाधिः कुत्र भवति? कस्य उपाधिः इति संज्ञा इति चेत् उप आधिः, उप इति उपसर्गः वर्तते। यः उप इति उपसर्गस्य सामीप्यम् इत्यर्थः। यः स्वसमीपे विद्यमाने वस्तुनि स्वस्य धर्मं संक्रामयति, अवभासयति, सः उपाधि। यथा प्रसिद्धः अयं दृष्टान्तः, स्फटिकः लोहितः, लोहितः रक्तवर्णः, स्फटिकः वस्तुगत्या स्वच्छः, तथापि कदाचित् लोहितः स्फटिकः इति व्यवह्रियते। तत् कुतः? जपाकुसुमं तत्र वर्तते, जपाकुसुमगतं लौहित्यं स्फटिके भासते, अतः जपाकुसुमम् उपाधिः इत्युच्यते। वस्तुतः स्फटिकः स्वच्छ एव। अत्र किं जातं? केवलं जपाकुसुमगत लौहित्यरूपधर्मः स्फटिके भासते, अतः जपाकुसुमम् उपाधिः, तावता स्वयं सः स्फटिकः लोहितः जातः इति न। अत एव उपाधेः लक्षणम् एवम् उच्यते, कार्य अनन्वयी व्यावर्तकः वर्तमानश्च। कार्य अनन्वयित्वे सति व्यावर्तकत्वे सति वर्तमानत्वम् इति उपाधेः लक्षणम्। यथा अत्रैव दृष्टान्ते पश्यामः, स्फटिकाः बहवः सन्ति, कस्यचन स्फटिकस्य समीपे जपाकुसुमं वर्तते, तेन सह स्फटिकः रक्तो जातः। यदा सः स्फटिकः केनचित् इष्यते तदा सः वदति लोहितं स्फटिकम् आनय। बहवः स्फटिकाः सन्ति, इदानीं लोहितः स्फटिकः आनेतव्यः। यदा सः स्फटिकः आनीयते तदा लौहित्यविशिष्टः स्फटिकः नानीयते। कुतः? वस्तुगत्या लौहित्यं नास्त्येव स्फटिके। तथापि अत्र व्यवहारः जातः, इतरेभ्यः स्फटिकेभ्यः व्यावृत्तिस्तु जाता, अतः व्यावर्तकत्वम् इति अंशः अस्ति। तस्मिन् काले वर्तते, आनयनक्रिया यदा भवति तदा तस्मिन् काले जपाकुसुमम् अस्ति, अतः वर्तमानत्वम् अस्ति। किन्तु आनयनक्रियायां जपाकुसुमस्य सम्बन्धो नास्ति। तस्मात् कार्य अनन्वयित्वम्। एवमिदम् उपाधिर्लक्षणम्। प्रकृतेपि तथैव वृत्तिः उपाधिः इति यदा वदामः तदा वृत्तिः वेदान्तवाक्यजन्य वृत्तौ स्वयं विषयो न भवति, किन्तु भवति वर्तमानत्वम् अस्ति। यथा अन्यः अत्र दृष्टान्तः भवति, अन्तःकरण उपहितं चैतन्यं साक्षी इत्युच्यते। साक्षिणः निरूपणावसरे अन्तःकरण उपहितं चैतन्यम्, साक्षी विषयान् प्रकाशयति, अंतःकरणं तदानीं भवति, भवति चेदपि अंतःकरणे प्रकाशकत्वरूपः गुणः नास्ति अंतःकरणस्य जडत्वात्। अतः अंतःकरणम् अत्र उपाधि। एवम् अनेके दृष्टान्ताः भवन्ति। प्रकृते च वृत्तिः उपाधिः, उपाधित्वादेव सः बोधे विषयो न भवति, किन्तु भवति। अतः भास्यतया भानं, शाब्दबोधरूपं भानं यदा जातं तदा तत्र भास्यन्तु ब्रह्मैव, भास्यकोटौ वृत्तिः न प्रविशति, किन्तु भवति। अतः अत्र स्वविषयत्वम् इति दोषः नायाति। पुनः तत्र अन्यः प्रश्नः, एवं यदा वृत्तिर्जाता, ब्रह्म इदमेव वृत्तिज्ञानं ब्रह्मज्ञानम् इत्युच्यते। ब्रह्मज्ञानञ्च अज्ञानं तत्कार्यं सर्वं ब्रह्मभिन्नं सर्वं नाशयति। अतः अस्य तथाविधं सामर्थ्यं वृत्तिज्ञानस्य ब्रह्मभिन्नस्य सर्वस्यापि निवर्तकम्। इयं वृत्तिः यदा जाता ततः अन्यत् सर्वं निवर्तेत, अविद्या तत्कार्यं सर्वं निवर्तेत,
किन्तु वृत्तिस्तु या इयं जाता अस्याः वृत्तेः का गतिः? किम् इयं वृत्तिः तथैव तिष्ठति वा? वृत्तिः जाता चिरकालं तु न तिष्ठति, वृत्तिस्तु नश्यत्येव। किन्तु नश्यति इति वक्तुं न शक्यते, यतः यदि न नश्यति इत्युच्यते तर्हि अद्वैतं ब्रह्म भवितुं नार्हति। ब्रह्म तु अस्माभिहितं, तेन सह इयं वृत्तिरपि तिष्ठति चेत् तर्हि द्वैतस्य प्रसक्तिः। अतः वृत्तिः नश्यति इति वक्तव्यं। किन्तु कथं नश्यति? नाशकं किम्? अन्यस्य नाशकं, किन्तु अस्याः वृत्तेः नाशकम् अन्यत् किमस्ति? नाशकान्तरं नास्ति इति चेत् तत्र इदं समाधानम् उच्यते, अस्याः वृत्तेः नाशार्थं पुनः अन्यत् किञ्चित् नापेक्षितम्। इदमेव शास्त्रे कतकरजोन्यायः इत्यपि उच्यते। यथा जलस्य शोधनाय तत्र प्रक्षिप्तं कतकरजः, तत्र प्राचीनकाले जलस्य शोधनार्थम् उपयुज्यमानं द्रव्यं, तत् जले विद्यमानम् अन्यत् मालिन्यं सर्वं निवर्तयति, अस्य निवर्तनार्थं पुनः अन्यत् किमपि नापेक्षते। एवमेव वृत्तिज्ञानं यदा जातं तदा सा वृत्तिः अन्यत् सर्वं ब्रह्मभिन्नं नाशयति, स्वयमपि नश्यति। अस्याः वृत्तेः नाशार्थम् अन्यः उपाधिः अथवा अन्यत् निवर्तकं किमपि नापेक्षितम्। इदं सर्वं भामतीमतरीत्या। अत एव तत्र शुद्धं ब्रह्मेति विषयीकुर्वाणा वृत्तिः स्वस्वेतर निवृत्तिहेतुरुदयते स्वस्यापि उपाधित्व अविशेषात् इति उक्तम्। स्वयमपि कश्चन उपाधिः, वृत्तिः उपाधिं सर्वं निवर्तयति, वृत्तिरपि उपाधिरेव। अतः वृत्तिः स्वस्य निवृत्त्यर्थम् अन्यत् नापेक्षते, स्वयमेव नश्यति। तस्मात् अत्र अद्वैतस्य भङ्गो नास्ति। एवं भामती मते स्थित्वा यदा विचारयामः तदा उपहितं ब्रह्म विषयः इत्येव सिद्धान्तः तिष्ठति। अनन्तरम् अस्मिन् विषये किञ्चिदिव विवरणकाराणां मतं भिन्नमस्ति। तेषां रीत्या शुद्धं ब्रह्मैव विषयः, अज्ञानस्य विषयः अपि शुद्धं, ज्ञानस्य विषयः अपि शुद्धं ब्रह्मैव। एवञ्च समानविषयकत्वमस्ति। ज्ञानेन अज्ञानं निवर्तते इति यदा वदामः तदा अज्ञानस्य यः विषयः स एव विषयः यदि ज्ञानस्य भवति तर्हि ज्ञान अज्ञानयोः समानविषयकत्वम् आगतं, तेन तज्ज्ञानम् अज्ञानं निवर्तयति इति सिद्ध्यति। अतः शुद्धब्रह्मविषयकम् अज्ञानं तच्च अज्ञानं शुद्धब्रह्मविषयकज्ञानेन निवर्तते, किञ्च ज्ञानेन अज्ञानं निवर्तते। अत्र उपहितं ब्रह्म इति न वक्तव्यम् इति ते मन्यन्ते। तत्र कथम् एवं निरूप्यते इत्युक्तौ, यदि उपहितं ब्रह्म वृत्तेः विषयः इत्युच्यते तदानीम् एवं वर्तते, उपहितस्यापि मिथ्यात्वम् इष्टम् इति। अर्थात् उपहितं ब्रह्म विषयश्चेत् किं ब्रह्मणः तत्र मिथ्यात्वं वक्तुं शक्यं? कथं मिथ्यात्वं स्यात् ब्रह्मणः? यदि वृत्तेः उपहितं ब्रह्म विषयः इत्युच्यते इति चेत् तत्र पूर्वं ब्रह्मणः रूपद्वयम् उक्तम्। एकं तु स्वस्वरूपम् अकल्पितम्, उत्पत्तिविनाशरहितम्, अन्यत्तु औपाधिकम्। औपाधिकं रूपं तु अविद्याकल्पितत्वात् अवश्यं नश्यति। यतः अविद्यायाः कल्पितत्वात् अविद्याकल्पितम् इदम् औपाधिकं रूपमपि न नित्यम्, अतः निवर्तते इति वक्तव्यम्। यदि विषयः निवर्तते तर्हि तद्विषयकं ज्ञानं जायमानं कथं प्रमा स्यात् इति प्रश्नः। यतः प्रमा, इदानीं वेदान्तवाक्यं प्रमाणं, ब्रह्म प्रमेयं, ब्रह्मज्ञानञ्च प्रमा इति वक्तव्यं। तदानीं ब्रह्मज्ञानं प्रमा चेत् प्रमायाः इदं लक्षणम्
अनधिगत अबाधितार्थ विषयक ज्ञानं प्रमा इति। अस्य कः अर्थः? यस्य विषयस्य बाधो नास्ति, यश्च विषयः पूर्वं न अधिगतः न ज्ञातः, तद्विषयकं ज्ञानं प्रमा इत्युच्यते। अनधिगतः स्यात् विषयः, अबाधितश्च स्यात्, तद्विषयकं ज्ञायमानं ज्ञानं प्रमा। अतएव यः विषयः बाध्यते तद्विषयकं ज्ञानम् अप्रमा इत्युच्यते। यथा अयं प्रसिद्धः दृष्टान्तः। आपणे यदा रजतविषयकं ज्ञानं जातं तत्र रजतस्य बाधो नास्ति, तत्र रजतं तथैव अस्ति, अतः तत्र रजतविषयकं ज्ञानं प्रमा। किन्तु यदा शुक्तौ रजतज्ञानं जायते तदा तज्ज्ञानं तु प्रमा भवितुं नार्हति। कुतः? तत्र पश्चात् समीपं गत्वा यदा पश्यति नेदं रजतम् इति रजतं निषिध्यते। अत एव बाधितार्थविषयकम् इदं रजतज्ञानं, तस्मादेव इदं न प्रमा। एवञ्च बाधितार्थविषयकज्ञानम् अप्रमा, प्रकृते च उपाधेः कल्पितत्वात् उपहितस्य ब्रह्मणः अपि कल्पितत्वम् इष्टम् इति यदि उच्यते तर्हि उपहितब्रह्मविषयकम् इदं ज्ञानं, वृत्तिरूपं ज्ञानं कथं प्रमा स्यात्? विषयः अबाधितश्चेदेव ज्ञानं प्रमा। इह तु उक्तरीत्या विषयः बाध्यते, यतः विषयः अविद्याकल्पितः, तेन अविद्याकल्पितं सर्वं बाध्यते, बाधितार्थविषयकत्वात् तत्त्वमस्यादि वाक्यजन्यज्ञानमपि प्रमा न स्यात्। अतः किं वक्तव्यं? शुद्धं ब्रह्मैव वेदान्तवाक्यजन्यवृत्तौ विषयः इति विवरणकाराः मन्यन्ते। तत्र प्रश्नः, यदि शुद्धे ब्रह्मणि वृत्तिविषयत्वम् उच्यते तर्हि तद् ब्रह्म कथं शुद्धं स्यात्? शुद्धम् इति पदस्य कः अर्थः? कल्पितं किमपि रूपं न स्यात्, साक्षी चेता केवलो निर्गुणश्च इति प्रसिद्धा श्रुतिः। शुद्धं ब्रह्म निर्गुणं निर्विशेषं निरुपाधिकं, यः कोऽपि जातिः गुणः क्रिया सम्बन्धः, यः कोऽपि विषयः विशेषः ब्रह्मणि नास्ति। तत् शुद्धं ब्रह्म, तस्मिन् इदानीं वेदान्तवाक्यजन्यवृत्तिविषयत्वम् अस्ति इत्युच्यते। तदानीं विषयत्वेन धर्मेण सहितं तद् ब्रह्म शुद्धं कथं स्यात्? विषयत्वादि सर्वधर्मरहितत्वादेव तद्ब्रह्म शुद्धम्। यदि विषयत्वम् इदानीं तत्र उच्यते तर्हि तद्ब्रह्म शुद्धं न स्यात्। तत्र इदं समाधानम् उच्यते, शुद्धं ब्रह्मैव, किन्तु शुद्धे ब्रह्मणि बहवः धर्माः कल्पिताः भवन्ति। सर्वोऽपि प्रपञ्चः ब्रह्मणि कल्पितः। इदानीम् अस्माभिः ब्रह्मणि यः वृत्तिविषयत्वरूपधर्मः उच्यते सः न अकल्पितः, सोऽपि कल्पित एव। अतः कल्पितेन केनचित् धर्मेण शुद्धं ब्रह्म अशुद्धं तु न भवति। तत्र अध्यासभाष्ये भगवत्पादैरुक्तं, तत्रैवं सति तत्कृतेन गुणेन दोषेण वा अणुमात्रेणापि स न संबध्यते। यदा यत्र क्वचिदधिष्ठाने अन्यत् किञ्चित् अध्यस्यते, आरोप्यते, तदा आरोपितेन धर्मेण तदधिष्ठानं दूषितं न भवति। रज्जौ सर्पस्य आरोपः कृतश्चेत् तर्हि सर्पस्य ये धर्माः ते धर्माः रज्जौ नायान्ति। कुतः? सर्पस्य कल्पितत्वात्। अतः कल्पितेन धर्मिणा अथवा धर्मेण अधिष्ठानं दूषितं न भवति। एवं सति प्रकृते ब्रह्मणि वृत्तिविषयत्वरूपः धर्मः कल्पितः, न तु पारमार्थिकः। यदि पारमार्थिकः स्यात् तर्हि ब्रह्म शुद्धं न स्यात्, अथवा ब्रह्मणः
अद्वैतत्वं कथम् इति प्रश्नः, किन्तु तथा नोच्यते। किन्तु कश्चन धर्मः वेदान्तवाक्यजन्यवृत्तिविषयत्वरूपः धर्मः ब्रह्मणि कल्पितः अङ्गीक्रियते। वार्तिककारेऽपि अन्यत्र एवं श्लोकः प्रणीतः, अक्षमा भवतः केयं साधकत्वप्रकल्पने किं न पश्यसि संसारं तत्रैवाज्ञानकल्पितम्। ब्रह्मणि सर्वोऽपि प्रपञ्चः कल्प्यते, तर्हि कश्चन धर्मी कल्प्यते, कश्चन धर्मः कल्प्यते इति तत्र एकस्य धर्मस्य धर्मिणो वा कल्पनेन न दोषः। सर्वोऽपि प्रपञ्चः यस्मिन् ब्रह्मणि कल्पितः तत्र वृत्तिविषयत्वरूपः कश्चन धर्मः अङ्गीक्रियते चेत् न दोषाय। अतः शुद्धस्य तत्र विषयत्वं सम्भवति। इदमपि अत्र विचारणीयं, वृत्तिः उत्पद्यते नश्यति इति उक्तं। यतः सर्वाः अपि वृत्तयः तथैव। यथा प्रत्यक्षप्रमाणेन लोके घटाकारा वृत्तिर्जाता चेत् सा वृत्तिः नश्यत्येव। वृत्तेः सविरोधवृत्त्युत्पत्तिपर्यन्तं स्थायित्वाभ्युपगमादित्यस्ति। घटाकारा वृत्तिः काचित् जाता, सा कियत्पर्यन्तं तिष्ठति इत्युक्तौ अन्या वृत्तिः यावन्नोत्पद्यते तावत् इयं वृत्तिः तिष्ठति। एवं लोके सर्वत्र भवति। किञ्च या वृत्तिः सा नश्यति। तर्हि वेदान्तवाक्यजन्यवृत्तिरपि नश्यति, स्वयमेव नश्यति इत्यपि पूर्वमुक्तं। किन्तु तत्र चैतन्यं यद्वर्तते, अतः ज्ञानं नाम न केवला वृत्तिः न वा केवलं चैतन्यम्। अतः तत्र वृत्तेः नाशेऽपि चैतन्यस्य का गतिः? किं तत् चैतन्यं तथैव तिष्ठति उत वृत्तिरिव नश्यति? नश्यति इति तु वक्तुं न शक्यते। तदा उच्यते वृत्तेः नाशेऽपि तत्र प्रतिबिम्बितं चैतन्यं तथैव तिष्ठति। यथा दर्पणे मुखस्य प्रतिबिम्बः जातश्चेत् दर्पणरूपः उपाधिरस्ति, अतः प्रतिबिम्बो जातः। यदि दर्पणमेव नास्ति तदानीं तावत्पर्यन्तं दर्पणे यः प्रतिबिम्बः जातः तस्य का गतिः? यदि चेत् तत्र उपाधेः नाशे सति बिम्बस्य प्रतिबिम्बः जातः पूर्वमासीत्, उपाधेः नाशे सति तत्र प्रतिबिम्बितं यद्वस्तु तत् बिम्बत्वेन रूपेणैव अवतिष्ठते। यथा दर्पणे मुखस्य प्रतिबिम्बो जातः, तदानीं दर्पणः नष्टश्चेत् प्रतिबिम्बितं मुखं तु न नश्यति। तर्हि किं तथैव तिष्ठति वा? तथैव तिष्ठति, किन्तु बिम्बात्मना तिष्ठति। पूर्वं दर्पणे प्रतिबिम्बितत्वेन रूपेण आसीत्, इदानीं बिम्बत्वेन तिष्ठति। प्रकृते च वेदान्तवाक्यजन्यवृत्तौ ब्रह्म चैतन्यं प्रतिबिम्बते, अतः वृत्तिः उपाधिः। वृत्तौ चैतन्यस्य प्रतिबिम्बः आसीत्, वृत्तिः नष्टा चेत् तत्र प्रतिबिम्बितं चैतन्यं बिम्बभूतचैतन्यात्मना अवतिष्ठते। अतः वृत्तिज्ञानं नाम वृत्तिः चैतन्यम् इति अत्र अस्ति अंशद्वयं। वृत्तिः नश्यति, चैतन्यं तु बिम्बत्वेन रूपेण तथैव तिष्ठति। तस्मात् वृत्तेः नाशः अपि अङ्गीक्रियते, अद्वैतस्य भङ्गोऽपि नास्ति। अयञ्च विषयः अनेकेषु ग्रन्थेषु प्रतिपादितः। विशिष्य यदा प्रपञ्चस्य मिथ्यात्वं प्रतिपादनीयं तदानीं तत्र कश्चन दृश्यत्वम् इति हेतुः पश्चाप्यते। यतः प्रपञ्चो मिथ्या, प्रपञ्चः मिथ्या इति प्रतिज्ञायां हेतुः वक्तव्यः। यथा पर्वतः वह्निमान्, कुतः? धूमात्। एवं प्रपञ्चः मिथ्या, कुतः? दृश्यत्वादिति तत्र हेतुरुच्यते। चैतन्यस्वरूपं ब्रह्म तत् द्रष्टृ अथवा दृक् भवति। अन्यत् सर्वं दृश्यं दृक् दृश्ययोर्मध्ये दृक् अथवा द्रष्टृस्वरूपं ब्रह्म तन्नित्यं, दृश्यम् अनित्यम्।
एवञ्च दृश्यं किं भवति? अत्र प्रपञ्चः ब्रह्म भिन्नं सर्वं दृश्यम्। अतः प्रपञ्चस्य मिथ्यात्वसाधनावसरे तत्र हेतुरूपेण दृश्यत्वम् उपन्यस्यते। एवञ्च प्रपञ्चो मिथ्या दृश्यत्वात्। तत्र दृष्टान्तः कः इति चेत् उच्यते, अयं दृष्टान्तः अत्र प्रागपि उक्त एव अस्ति, शुक्तिरूप्यादिवत्। शुक्तौ रजतं दृश्यते, रज्जौ सर्पः दृश्यते। एवमेव स्वप्ने पदार्थाः बहुविधाः दृश्यन्ते। एतेषु सर्वेषु दृश्यत्वम् अस्ति। दृश्यत्वादेव तत्सर्वं मिथ्या। दृश्यं सर्वं मिथ्या चेत् तर्हि शून्यवादापत्तिः कुतो न स्यात्? यतः सर्वं दृश्यं मिथ्या इति चेत् दृश्यस्य मिथ्यात्वेपि द्रष्टृभूतं ब्रह्म तु सत्यमेव, अतः न शून्यवादापत्तिः। तस्मात् दृश्यत्वम् इति अयं हेतुः सर्वेषु भवति, ब्रह्मभिन्नेषु सर्वेषु भवति। तत्र हेतवः अनेके भवन्ति। दृश्यत्वम् इति अयं हेतुः प्रसिद्धः हेतुः। एवम् अन्येपि हेतवः जडत्वात्, परिच्छिन्नत्वात्, अंशित्वात् इत्यादिकम् उच्यते। जडत्वं सर्वेषु ब्रह्मभिन्नेषु अस्ति। जडत्वम् अचेतनत्वं ब्रह्मभिन्नं सर्वम् अचेतनमेव। एवं परिच्छिन्नत्वं ब्रह्मभिन्नं सर्वमपि परिच्छिन्नमेव। देशतः कालतः वस्तुतश्चेति परिच्छेदः त्रिविधः इति अयं विषयः प्रसिद्धः। एवमेव अंशित्वादित्यपि उच्यते। अंशो नाम अवयवः। अतः अंशित्वान् नाम यः अवयवी, अवयवैः कृतः कार्यम् इति यावत् कार्यत्वादपि प्रपञ्चो मिथ्या। तत्र दृश्यत्वम् इति हेतुं स्वीकृत्य यदा विचारयामः, किं नाम दृश्यत्वम्? आपाततः पश्यामश्चेत् यः दृष्ट्या विषयीक्रियते, चक्षुरिन्द्रियेण वा अन्येन वा दृश्यते, तत् दृश्यम् इति आपाततः भाति। किन्तु तथा स्वीकारे तत्र अनेके दोषाः भवन्ति। यतः दृश्यत्वं ब्रह्मभिन्नेषु सर्वेष्वपि यथा स्यात् तथा वक्तव्यम्। ब्रह्मभिन्नेषु सर्वेषु भवेत्, ब्रह्मणि च न भवेत्। अत एव इदं शास्त्रे अव्याप्तिः अतिव्याप्तिः इति दोषत्रय, अव्याप्तिः अतिव्याप्तिः असम्भवः, दोषत्रयरहितः धर्मः एव लक्षणं भवति। पुनश्च अनुमानप्रयोगे सति यः हेतुः सः पक्षे सर्वत्र स्यात्, क्वचिदस्ति क्वचिन्नास्ति, तर्हि सः हेतुर्न भवति। यदि पक्षे हेतुः नास्त्यैव तर्हि स्वरूपासिद्धिः इति दोषः। यदि पक्षे क्वचिदेकदेशे हेतुरस्ति, सर्वत्र नास्ति, तदानीं तु सः भागासिद्धिः इति दोषाय भवति। एवञ्च दृश्यत्वम् इति यदि हेतुः, तदानीम् इदं दृश्यत्वं ब्रह्मभिन्नेषु सर्वेषु स्यात्। किन्तु प्रागुक्त्यरीत्या आपाततः यः अर्थः भाति, तस्य स्वीकारे सति क्वचित् अव्याप्तिर्भवति। यतः पूर्वमस्माभिः इदं द्वयं दृष्टं, वृत्तिव्याप्यत्वं फलव्याप्यत्वम् इति। इदं कुत्र सम्भवति इत्युक्तौ, यदि तस्य विषयस्य अपरोक्षयोग्यत्वं वर्तते तदानीमेव सम्भवति। यतः अर्थः कश्चित् अपरोक्षः भवति, कश्चित् परोक्षः। घटः इति विषयं स्वीकुर्मश्चेत् घटाकारवृत्तिः तत्र जायते, घटः अपरोक्षः भवति। घटाकारवृत्तिर्जाता, वृत्त्या आवरणं नष्टम्, अनन्तरं चिदाभासेन घटस्य प्रकाशोऽपि जातः। किन्तु केचन विषयाः प्रत्यक्षयोग्या एव न भवन्ति। अतः तद्विषयाः वृत्तयः अपि न जायन्ते। तथा च वृत्तेः अभावे सः विषयः कथं प्रकाशते, कथं वा सः वृत्तिव्याप्यः, कथं वा सः फलव्याप्यः इति विचार्यमाणे, वृत्त्या अपरोक्षवृत्तिश्चेत् वृत्त्या आवरणं नश्यति, सर्वाः वृत्तयः आवरणं न नाशयन्ति। यथा अनुमानप्रमाणेन काचित् वृत्तिः जाता, तया वृत्त्या वस्तुनः अस्तित्वम् अवगम्यते, न तु सः विषयः प्रकाशते। अत एव आवरणं
क्वचित् आवरणं केवलं भानम् आवृणोति, क्वचित् सत्त्वमपि। असत्त्वावरणम् अभानावरणम् इत्युच्यते। विषयः अस्ति, प्रकाशते च। घटाकारा वृत्तिः जाता चेत् तर्हि घटः अस्ति, तत्र असत्त्वावरणं निवृत्तम्, एवं घटः भाति, अभानावरणमपि निवृत्तम्। किन्तु ये विषयाः सर्वदा अतीन्द्रियाः, यथा धर्मः अतीन्द्रियः, तत्र अपरोक्षवृत्तिरेव न जायते। वृत्तेः अभावादेव सः न प्रकाशते। अस्ति किन्तु न प्रकाशते। अनुमानप्रमाणेन अथवा शब्दप्रमाणेन वा धर्मस्य अस्तित्वं तावत् ज्ञातं, किन्तु प्रत्यक्ष अयोग्यत्वादेव सः न प्रकाशते। अतः ब्रह्म भिन्नेषु यथा स्यात् दृश्यत्वं तथा वक्तव्यं भवति। तस्मात् इदं फलव्याप्यत्वम् इति यत् पूर्वमुक्तं तत् दृश्यत्वम् इति नोच्यते। तर्हि किं वक्तव्यम् इत्युक्तौ वृत्तिविषयत्वं, तदेव वृत्तिव्याप्यत्वम् इत्युच्यते। अतः वृत्तिव्याप्यत्वम् अथवा वृत्तिविषयत्वम् इति स्वीकारे सति इदं सर्वत्र ब्रह्मभिन्ने सर्वत्रापि आयाति। तस्मादेव सः तत्र हेतुत्वेन स्वीकृतः। तत्र च उक्तरीत्या इदानीं भामतीमतरीत्या विचार्यमाणे उपहितं ब्रह्मविषयो भवति, विवरणरीत्या विचार्यमाणे अत्र शुद्धं ब्रह्मैव विषयः इति अयं विषयः भाष्ये तथा विस्तरेण न दृश्यते, किन्तु इतरेषु ग्रन्थेषु भाष्ये सूचितः अयं विषयः विस्तरेण प्रतिपादयति। यद्वाक्यं पूर्वम् उदाहृतं, न हि शास्त्रम् इदन्तया विषयभूतं ब्रह्म प्रतिपिपादयति। विषयः वेद्यः विषयः अन्यः, वेदिता अन्यः इत्येवं वेद्य वेदितृ वेदनादि भेदघटितम् इदं ज्ञानं न भवति। यद्यपि पूर्वं तथैव, पूर्वं तु वेदान्ताः प्रमाणं, ब्रह्म प्रमेयं, ब्रह्म विषयकं ज्ञानं प्रमा इत्येव, किन्तु ततः परम् अयं भेदः नावशिष्यते। अत एव तत्र अन्विष्टस्यात् प्रमातैव पाप्मदोषविवर्जितः, अन्वेष्टव्यात्मविज्ञानात् प्राक् प्रमातृत्वमात्मनः। अन्विष्टस्यात् प्रमातैव पाप्मदोषविवर्जितः। यावत्पर्यन्तं तत्त्वमस्यादि वाक्यजन्यं ज्ञानं न जातं तावत्पर्यन्तं जीवः प्रमाता, वेदान्तवाक्यं प्रमाणम् इति भेदः। यदा अयं प्रमाता जीवः वेदान्तवाक्यरूपप्रमाणेन ब्रह्मविषयकप्रमां प्राप्तवान्, इतः परम् अयं प्रमाता प्रमा पुनश्च प्रमेयम् इति भेदः नावशिष्यते। प्रमाति वृत्तिरूपप्रमा नष्ट, प्रमाता प्रमेयम् इति द्वयमस्ति। प्रमाता तु जीवः, प्रमेयभूतं ब्रह्मैव जातः। अतः इतः परं प्रमातृ प्रमेयम् इति भेदो नावशिष्यते। एवञ्च तत्त्वमस्यादि वाक्यजन्य वृत्तेः अयं विशेषः सर्वमपि प्रमातृ प्रमेय प्रमारूपं भेदं निवर्तयति। पुनश्च शब्दजन्यमपि इदं ज्ञानम् अपरोक्षं भवति। तत्त्वमस्यादि वाक्यजन्या वृत्तिः अथवा ज्ञानम् इति यदा वदामः तदा अस्य शाब्दज्ञानस्य अयं विशेषः, अयं बोधः शब्देन जातश्चेदपि परोक्षः न भवति, किन्तु अपरोक्षः, अपरोक्षबोधं जनयति। अपरोक्षबोधं तत्र पञ्चदशीकाराः वदन्ति, पूर्वं यस्य सर्वात्मना तत्त्वमस्यादि वाक्यजन्यज्ञानं प्राप्तुं योग्यता नासीत्, तस्य पूर्वं तत्त्वमस्यादि वाक्यजन्यम् अपि ज्ञानं परोक्षतया भाति। किन्तु प्राक् परोक्षावभासिते, वाक्यम् अप्रतिबद्धं सत् प्राक् परोक्षावभासिते करामलकवद्बोधम् अपरोक्षं प्रसूयते। पूर्वं प्रतिबन्धः यदा आसीत् तदा
एतद् वेदान्तवाक्यजन्यमपि ज्ञानं परोक्षमिव भाति किन्तु प्रतिबन्धस्य निवृत्तौ सत्याम् अपरोक्षं बोधं प्रसूयते जनयति। अतः इदं वाक्यजन्यमपि ज्ञानम् अपरोक्षम् अपरोक्षं ज्ञानम् इदं वृत्तिरूपं प्रागुक्तरीत्या मतभेदेन अत्र उपहितं ब्रह्मविषयः शुद्धं ब्रह्मविषयः इति अस्माभिः विवेकः प्राप्तव्यः। अस्तु, एतावता इमं विषयम् अत्र उपसंहर्तुम् इच्छामि। बहुभ्यः वर्षेभ्यः इयं व्याख्यानमाला शङ्कराचार्याणां जन्मदिवसम् उपलक्ष्य प्रवर्तमाना वर्तते। अहमपि बहुधा भागं गृहीतवान्। सर्वेभ्यः अत्र ये आयोजकाः सन्ति व्याख्यानमालायाः तेभ्यः सर्वेभ्यः नितिन् श्रीधर प्रभृतिभ्यः सर्वेभ्योऽपि मदीयाः धन्यवादाः, अभिनन्दनानि, अभिवन्दनानि च। नमो नमः। धन्यवादः आचार्य। Thank you so much. Viewers, we have many such sessions coming up. Today at 7 p.m. India time, Arunesh Mahadevan will be talking on Jnana Bhakti Samanvaya in Shankara's Gita Bhashya. We also have a Vedanta workshop coming up in July. Introduction to Vedanta by Nima Majumdar, and this runs 2nd to 6th July. It is Tamil Nadu. So please join all these sessions and benefit from this wonderful knowledge. Thank you and namaste.